ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तिङन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अवान्तरप्रकरणं कर्मकर्तृतिङ् प्रकरणम् अस्माकं क्रमे गते पाठे सम्पन्नम्। अस्य प्रकरणस्य अन्तिमः पञ्चमः पाठः अस्माकं क्रमे सम्पन्नतां गतः। ततः अस्मिन् पाठे अस्माभिः एकं सूत्रं पठितम् अन्तिमं कुशिरञ्जोः प्राचां षण्परस्मैपदञ्च। प्राचां मते नाम प्राचाम् आचार्याणां मते कुशरञ्ज इत्यनयोः द्वयोः धात्वोः तत्र कर्मकर्तरि यक् न भवति, परन्तु यग् विषये शन् भवति इति उक्तम्। तत्र परस्मैपदविधानमपि एतेन भवति। कर्मवद्भावात् आत्मनेपदपदमपि प्राप्तमासीत्, परन्तु परस्मैपदविधानमपि अत्र भवति इति। कर्मवद्भावात् भावकर्मणोः इत्यनेन आत्मनेपदं यत् प्राप्तं भवति तस्य अपि अपवादः अत्र भवति। कुष्यति वा पादः स्वयमेव, रज्जति वा वस्त्रं स्वयमेव इति। यकः अविषये तु अस्य न प्रवृत्तिः, अतः कोशिशीष्ट रङ्क्षीष्ट इत्यादिषु परस्मैपदं न भवति, परन्तु आत्मनेपदमेव भवति इति भावः शन्नपि न भवति इति। यतः यक् सार्वधातुकविषयः न तु आर्धधातुकविषयः इति तत्र उक्तम्। ततः गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थमासन्। कोशिशीष्टेति आर्धधातुकत्वेन यगविषयत्वान्न शन् तत्सन्नियोगशिष्टत्वात् परस्मैपदञ्च शनभावे सति न भवति इति भावः। रङ्क्षीष्ट इति रञ्जेः स्यूटि जस्य कुत्वेन गः तस्य चर्त्वेन कः अनुस्वारपरसवर्णौ अत्र कर्मकर्तृप्रकरणे सर्वत्र पच्यते ओदनः स्वयमेव भिद्यते काष्ठं स्वयमेव इत्यादौ स्वयं शब्दस्य आत्मना करणेन इत्यर्थः, न तु आत्मना कर्त्रा इति। तथा सति कर्मण्येव लः स्यात् इति अणेर्णौ इति सूत्रे कैयटे स्पष्टम् इत्युक्तम् इति उद्ग्रन्थस्थः शेखरादिस्थः विचारः अत्र उक्तः। शेखरादिषु कैयटमादाय चर्चितं स्यात् इति चिन्तय। मूले तु अयं विचारः नास्ति, तथापि इतोपि उद्ग्रन्थस्य दर्शनाय मनसि बीजारोपणं करोति अस्माकं बालमनोरमा व्याख्याकारः। अस्तु इति एतावत्पर्यन्तः व्याख्याभागः, एतावांश्च विशेषः गते पाठे गते प्रकरणे च सम्पन्नः अभूत्। अयं पञ्चमः पाठः कर्मकर्तृप्रकरणस्य अन्तिमश्च पाठः सम्पन्नः। अधुना अस्माकं क्रमे निङन्ते लकारार्थप्रकरणस्य आरम्भः भवति। लकारार्थप्रकरणस्यास्य अस्माकं क्रमे प्रथमः पाठः तत्र आरब्धो भवति। अत्र मूले ग्रन्थकारः कथयति अथ लकारार्थप्रकरणम् इति। लकारस्य अर्थः लकारार्थः, लकारार्थस्य प्रकरणं लकारार्थप्रकरणम्, एवं खलु।
अथवा लकारार्थनिमित्तं प्रकरणं लकारार्थप्रकरणमिति उत्तरपदलोपि अपि विवक्षया चिन्तयितुं शक्यः। उत्तरपदलोपि समासोऽपि इति भावः। व्याख्याता अपि कथयति अथ लकारार्थप्रक्रिया निरूप्यते। लकारार्थे अपि काचित् विशिष्टा प्रक्रिया अस्ति। यद्यपि अर्थप्राधान्यमेव अत्र वर्तते, कदाचित् प्रक्रियागतोऽपि विशेषः स्यात्, तदपि द्रष्टव्यम्। मित्राणि, एतावत् पर्यन्तं वयं दशानां लकाराणां प्रक्रियां पठितवन्तः। तेषां दशानां लकाराणां सामान्येन अर्थोऽपि दृष्टः। वर्तमाने लट्, परोक्षे लिट्, एवं खलु। अनद्यतने लुट्, लृट्शेषे च, एवं खलु। अनद्यतने लङ्, ततः लोट् च इत्यनेन लोट् लकारः अथवा लोट् प्रत्ययः। ततः विधिनिमन्त्रणामन्त्रणाधीष्टसम्प्रश्नप्रार्थनेषु लिङ्, आशिषिलिङ् लोटौ। ततः लुङ् इत्यनेन लुङ् लकारः, एवं खलु। ततः लिङ् निमित्ते लृङ् क्रियातिपत्तौ इत्यनेन लृङ् लकारः च पठितः। नाम सर्वत्रापि तस्य लकारस्य कश्चन अर्थः दृष्टः, अस्मिन् अर्थे अयं लकारः भवति इति, एवं खलु। तर्हि लकारार्थः ज्ञाताः एव खलु। कुतः इदं प्रकरणं पृथक्तया, कः विशेषः अत्र इति चेत्, एतावता यः लकारार्थः अस्माभिः ज्ञातः सः तु सामान्येन ज्ञातः। नाम अयं लकारः भवति, अस्य अयमर्थः भवति। परन्तु विशेषेण इतोपि लकारस्य अथवा लकाराणाम् अर्थाः अस्माभिः इतोपि ज्ञेयाः वर्तन्ते। कदाचित् कस्यचित् लकारस्य अर्थे लकारान्तरम् अपि वाङ्मये दृश्यते, अथवा कदाचित् कस्यचित् लकारस्य अर्थे अर्थान्तरस्य योजनमपि विवक्षाधीनं वाङ्मये दृश्यते। उदाहरणाय कदाचित् भूतकालार्थे, यद्यपि अस्माभिः त्रयः लकाराः पठिताः मुख्यतया, लिट् लकारः, परोक्षे लिट्, ततः लङ् लकारः, अनद्यतने लङ्, लुङ् लकारः लुङ् इति। परन्तु कदाचित् कस्मिंश्चित् भूते, नाम कीदृशः भूतः, विशिष्टः भूतः सः, कदाचित् लृट् लकारः अपि विहितः भवति। परन्तु तत्र किञ्चित् इतोपि अर्थस्य कस्यचित् विशिष्टस्य अपेक्षा भवति, तदा एव तादृशभूतविशेषे लृट् लकारः भवति। लृट् लकारः सर्वात्मना अस्माभिः भविष्यत्कालाय पठितः, परन्तु कदाचित् सः भूतार्थे अपि भवति। सर्वदा न, तत्र निमित्तानि सन्ति, तानि निमित्तानि अस्माभिः ज्ञातव्यानि भविष्यन्ति। सत्सु तेषु निमित्तेष्वेव अयं एतादृशी व्यवस्था तत्र भवति। नाम यथा उदाहरणाय मया उच्यमानं वर्तते, यथा भूते लृट् अपि भवति, अतः तादृशी अपि विशिष्टा व्यवस्था संस्कृतभाषायां वर्तते, अथवा संस्कृतभाषायाः प्रयोगेषु वर्तते। लोके अपि सा व्यवस्था अस्ति, नाम संस्कृतलोके इति भावः। अतः तामिमां विशिष्टां व्यवस्थां वयम् अस्मिन् लकारार्थप्रकरणे पठिष्यामः। तत्र तावत् तृतीयाध्यायस्य द्वितीयपादस्य 12,000 सूत्रं पुरस्कृत्य
लकारार्थप्रपञ्चनम् अवशिष्टम् अष्टाध्याय्याम् अवशिष्टं लकारार्थप्रपञ्चनम् अत्र निरूप्यमाणं वर्तते। यद्यपि कदाचित् छन्दसि विशेषः स्यात् यदि तर्हि स विशेषस्तु वैदिकप्रक्रियायामेव पठिष्यते, परन्तु अयं विशेषः अत्र यः उच्यमानः अस्ति सः लोकसम्बद्धः विशेषेण भवति, लोके अपि वेदे अपि। परन्तु वेदे एव या व्यवस्था सा व्यवस्था तु वैदिकप्रकरणे ज्ञास्यते। तत्र अध्यायक्रमम् आश्रित्य वैदिकविषयः अखिलोऽपि अष्टाध्याय्याः वैदिकविषयः ग्रन्थकारेण व्याख्यास्यते। सेयं सूचना पूर्वमपि भवतां श्रोतॄणां कृते प्रदत्ता वर्तते, भवन्तः स्वयमपि जानीयुः। एवं प्रविशामः तर्हि प्रकरणम्। आद्यं सूत्रं भवति अभिज्ञावचने लृट्। तत्र मूले अपि अस्ति, व्याख्यात्रापि समग्रं सूत्रमिदम् उट्टङ्कितं वर्तते। अभिज्ञावचने तत्र व्याख्याता कथयति, नैव आदौ पदपरिचयं प्राप्नुमः। अभिज्ञावचन इति समस्तपदं वर्तते। सप्तम्यन्तम् अत्र पदं भवति, सप्तमीविभक्तेः एकवचनमिदं भवति। लृट्, लृट् इति प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तं भवति। एकः लृट् यः अस्माभिः पूर्वं पठितः लृट् शेषे च इत्यनेन, सः तु तृतीयाध्यायस्य तृतीये पादे पठ्यते। अयं तु लृट् तृतीयाध्यायस्य द्वितीये पादे वर्तते। समीचीनम्। इतः पूर्वं साक्षात् सूत्रं भवति अनद्यतने लङ्, ततः पूर्वं लुङ्, तानि सूत्राणि अस्माभिः पठितानि वर्तन्ते। अस्तु, इदानीं प्रकृते अभिज्ञावचने इत्येतस्य विग्रहविषये उच्यते। व्याख्याता तत्र आदौ अभिज्ञा नाम का इति कथयति। अभिज्ञा स्मृतिः सा उच्यते, बोध्यते अनेन इति विग्रहः। सम्यक्। प्रकृते अभिज्ञा इति उपपदे सति वच् इति धातुः ल्युडन्तः अभिज्ञावचने इति शब्दः, तस्य सप्तम्यन्तम् अभिज्ञावचने इति भवति। तदाह स्मृतिबोधिन्युपपदे इति। एवं खलु सूत्रार्थः द्रष्टव्यः। स्मृतिबोधिनि उपपदे, स्मृतिं बोधयति इति स्मृतिबोधि उपपदं यत् तस्मिन् उपपदे सति तादृशम् उपपदं किमपि वाक्ये भवेत् इति भावः। तत्रोपपदं सप्तमीस्थम् इति उपपदं यदस्ति तदिदम् उपपदं न। वस्तुतः तद् उपपदम् अत्र वक्तुं शक्यते इति अहं चिन्तयामि। भवन्तः अपि अत्र श्रोतारः चिन्तनं कुर्युः। कथमिति चेत् धातोः इति अधिकारः तृतीयाध्यायस्य प्रथमे पादे आरभ्यते। 91तमं सूत्रं तत्। तत्रुच्यते आतृतीयाध्यायपरिसमाप्तेः धातोः अयमधिकारः भवति। सम्यक्। ततः समनन्तरमेव उच्यते तत्रोपपदं सप्तमीस्थं। नाम एतस्मिन् धात्वधिकारे सप्तमीस्थं, सप्तमीनिर्दिष्टं यत् पदं तद् उपपदं भवति इति। तर्हि प्रकृते अभिज्ञावचने इति सप्तम्यन्तं यद् वर्तते तन्निर्दिष्टं स्मृतिबोधकम् अथवा स्मृतिवचनं पदम् उपपदम् अस्ति इति चेत् तर्हि तस्य उपपदत्वं गृहीतुं शक्यते। एवं खलु। समासस्तु प्रकृते न भवति, यतः उपपदमतिङ् इत्युच्यते खलु।
यतः तत्र अतिङ् इति ग्रहणं कृतं वर्तते। अत्र तु लृटः ग्रहणसामर्थ्यात् कस्यचित् तिङः उपस्थितिरपि भवति। अतः उपपदत्वं भवतु नाम, परन्तु समासादिप्रसङ्गः अत्र नास्ति इति अहं चिन्तयामि। तथा चेत् स्मृतिबोधिनि उपपदे इति एतादृशः अर्थः अपि अत्र लब्धः भवति इति मम मतिः। अत्र यदि मया अन्यथा स्वीकृतं स्यात् तर्हि भवन्तः परिष्कृत्य सिद्धान्तं शुद्धतया अपि गृहीतुं शक्नुवन्ति। सद्यः मम मनसि एते प्रश्नाः उत्थिताः, उपपदम् इत्येतस्य प्रकृते अनुवर्तनं भवतु वा न वा इति। अतः ते विचाराः भवतां पुरतः उपस्थापिताः, तावदेव। व्याख्याता कथयति, स्मृतिबोधकपदे समीपे प्रयुज्यमाने सति इत्यर्थः। तद् उदाहरणे इतोपि स्फुटीभविष्यति। व्याख्याता कथयति, भूते इत्यधिकृतम् अनद्यतने लङ् गतसूत्रमेव यदस्ति, एवं खलु। इत्यतः अनद्यतने इत्यनुवर्तते, तदाह भूतानद्यतने इति। मूले सूत्रार्थः समग्रः पठनीयः। स्मृतिबोधिनि उपपदे भूतानद्यतने धातोः लृट् स्यात् इति। एवं खलु। नाम स्मृतिबोधि उपपदं किमपि स्यात्, अथवा स्मृतिबोधकं किमपि उपपदं वाक्ये स्यात्, एवं खलु। ततः भूत अनद्यतने, नाम तादृश अनद्यतनभूतकालार्थे, नाम तादृशभूतकालार्थे यः कालः अद्यतनः न भवेत्, अनद्यतनः भवेत्, तथा चेत् धातोः लृट् इति प्रत्ययः भवति। लृट् इति लकारो वा भवति इति भावः। इदानीं स्मृतिबोधि उपपदं किं, तत्सर्वम् उदाहरणे स्फुटीभविष्यति। अग्रे कथयति, लङ इति मूले उक्तं खलु, लङोपवादः। यतः अनद्यतनभूते लङ् खलु विहितः, तदेव कथयति, अनद्यतने लङ् इत्यस्य अपवाद इत्यर्थः। तर्हि निमित्तानि पश्यन्तु, स्मृतिबोधि उपपदम् अपेक्षितं किमपि। उदाहरति, स्मरसीति। मूले पश्यन्तु उदाहरणं, स्मरसि कृष्ण गोकुले वत्स्यामः। कृष्णस्य कश्चन सखा अग्रजो वा तं स्मारयन् अस्ति। स्मरसि कृष्ण गोकुले वत्स्यामः। व्याख्याता कथयति, हे कृष्ण गोकुले अवसाम इति यत् तत् स्मरसि इत्यर्थः। नाम एकप्रकारेण अभिज्ञावचनं, नाम स्मृतिपरकं वचनम् इदं वर्तते। अत्र वाक्यार्थः कर्म, वाक्यस्य यः अर्थः भवति सः कर्मभूतः अत्र वर्तते। कृतं गोकुलवासं स्मरसीति यावत्, त्वं स्मरसि इति, कृष्ण त्वं स्मरसि गोकुले वत्स्यामः, एवं खलु। तर्हि प्रकृते स्मृतिबोधि उपपदं किम् अस्ति इत्येतत्, स्मृतिबोधि उपपदं स्मरसि इति वर्तते। तेनैव अत्र अभिज्ञावचनं गम्यमानम् अस्ति खलु, वा न वा। गोकुले वासः स्म्रियमाणः च अत्र वर्तते, एवं खलु। गोकुले वयं वासं कृतवन्तः इति त्वं कृष्ण स्मरसि इति भावः। एवं खलु।
पदम् उक्तमेव स्मरसि इति अस्ति। लृट् तर्हि क्व श्रूयते वाक्ये इति चेत् वत्स्यामः। वत्स्यामः इत्येतस्य रूपसिद्धिः अस्माभिः पूर्वं पठिता एव वर्तते। एवं खलु तत्र सस्यार्धधातुक इत्यनेन तत्र सकारस्य तकारादेशः विस्तरेण पूर्वं पठितः वर्तते। वसधातोः सर्वाणि रूपाणि साधितानि सन्ति। वत्स्यति वत्स्यतः वत्स्यन्ति वत्स्यसि वत्स्यतः वत्स्यतः वत्स्यामि वत्स्यावः वत्स्यामः। इतः परमपि वयं सर्वाणि रूपाणि न वदिष्यामः, यतः अत्र अर्थप्राधान्यं वर्तते। प्रक्रियागतप्राधान्यं तु क्रियापदानाम् अथवा तस्य धातोः तत्सर्वं पूर्वम् अस्माभिः पठितं वर्तते। व्याख्याता कथयति एवमिति, मूले कथयति एवं बुद्ध्यसे चेतयसे इत्यादि योगे अपि। बुद्ध्यसे चेतयसे इत्यपि अभिज्ञावचनानि एव सन्ति। एते अपि अभिज्ञावचने एव स्तः, यथा स्मरसि इति अस्ति। व्याख्याता कथयति स्मरसीति पदयोगः इव इति पदयोगे इव बुद्ध्यसे इत्यादि स्मृतिबोधकपदयोगे अपि लृडित्यर्थः। लृट् भवति इत्यर्थः। कथयति ननु बुद्ध्यत्यादेः बुध्यति चेतयसि चेतयति इत्यादिनां ष्टिपानिर्देशः व्याख्यात्रा क्रियमाणः अस्ति। बुद्ध्यत्यादेः स्मृतित्वेन रूपेण स्मृत्यर्थकत्वाभावात् कथमिह लृट् इत्यतः तेषामपि इति। नाम बुध्यतेः इत्यादीनां स्मृत्यर्थकत्वं न भवति खलु। अतः अभिज्ञावचनत्वेन अथवा बोधित्वेन कथं वा ग्रहणं। बुध्यसे चेतयसे इत्यादीनामपि भवेत्। मूले उक्तं खलु तेषां तेषामपि प्रकरणादिवशेन स्मृतौ वृत्तिसम्भवात्। प्रकरणादिवशात् सन्दर्भानुसारं तत्र बुध्यसे चेतयसे इत्यादीनां स्मृतौ वर्तनं भवितुम् अर्हति। कदाचित् प्रकरणादिवशात् बुध्यसे चेतयसे इत्यादयः प्रयोगाः अभिज्ञावचनार्थे अपि प्रयुक्ताः दृश्यन्ते अथवा प्रयुज्यन्ते। एवं खलु व्याख्याता कथयति पर्यवसानगत्या स्मृतिबोधकत्वात् तद्योगेऽपि लृट्। एवं खलु पर्यवसानं नाम तस्य बहवः अर्थाः भवन्ति। यथा अन्तः, समाप्तिः, उपसंहारः, निर्धारणं, निश्चयनम् इत्यादयः बहवः अर्थाः भवन्ति। तर्हि अत्र निर्धारणार्थोऽपि स्वीक्रियेत। यदि अस्यां पङ्क्तौ व्याख्यायाः अस्यां पङ्क्तौ तर्हि निर्धारणगत्या स्मृतिबोधकत्वात् तद्योगे नाम प्रकरणम् आदाय तत्र निर्धारणं क्रियताम्। इदानीम् अत्र अस्य क्रियापदस्य अयमर्थः वर्तते। नाम अभिज्ञावचनार्थः अत्र वर्तते प्रकरणद्वारा। प्रकरणं नाम तदेव क्वचित् यत्र पूर्वं प्रवृत्तं स्मार्यमाणं भवति। तादृशं प्रकरणं यदि वर्तते तदा एतेषामपि प्रयोगः भवितुम् अर्हति। तर्हि बुध्यसे कृष्ण गोकुले वत्स्यामः, चेतयसे कृष्ण गोकुले वत्स्यामः इत्यादयः प्रयोगाः कर्तुं शक्यन्ते। समीचीनं। व्याख्याता अग्रे कथयति एतदर्थमेव वचनग्रहणमिति भावः। अन्यथा अभिज्ञायां लृट् इत्येतावदपि सूत्रं वक्तुं शक्यते स्म खलु, परन्तु तथा नोक्तवान्। अतः वचनग्रहणद्वारा तत्र प्रकरणादिवशात् बुध्यसे चेतयसे इत्यादीनामपि अभिज्ञार्थकोटौ ग्रहणात् प्रकृते वयं अस्य लृटः प्रयोगं कर्तुं शक्नुमः इति भावः। समीचीनम्।
एवमेव तर्हि अन्यान् अपि प्रयोगान् वयं कर्तुं शक्नुमः। नाम अस्माकं दैनिके व्यवहारे अथवा अस्मदीये कस्मिंश्चित् प्रसङ्गे अपि वयमपि प्रयोगं कर्तुं शक्नुमः। स्मरसि पुत्र 20 वर्षेभ्यः पूर्वं पुरातनगृहे वत्स्यामः, अथवा 20 वर्षेभ्यः पूर्वं भवान् सेनां गमिष्यति एवं खलु। तर्हि तत्र कस्यचित् भ्रमः स्यात्, भोः 20 वर्षेभ्यः पूर्वं गमिष्यति नाम कथम् इति चेत् अभिज्ञावचने लृट्, अभिज्ञावचने तत्र अनद्यतनभूतार्थे लृटः प्रयोगः कर्तुं शक्यते। सम्यक् इति अयं कश्चन विशेषः एतत् सूत्रगतः भवति। इदानीं समनन्तरमेव अग्रिमं सूत्रम् अष्टाध्याय्याः यद्भवति तद् पठ्यमानं वर्तते। न यदि इत्यस्ति। न इति अव्ययपदं भवति, यदि इति सप्तम्यन्तं भवति, सप्तमीविभक्तेः एकवचनान्तं भवति। सम्यक्। तत्र यद् इति दकारान्तस्य शब्दस्य सप्तमी अस्ति एषा का यदि इति, न तु यदि इति इकारान्तम् अव्ययमत्र शङ्कनीयम्। तदेव व्याख्याता कथयति यदीति सप्तमी इति मत्वा आह यद्योगे, नाम यदि इति सप्तमी विभक्तेः एकवचनं वर्तते इति कृत्वा कथयति किम् उक्तविषये, नैव मूले उक्तं यद्योगे उक्तन्न। उक्तं किमुक्तम् एतावता व्याख्याता कथयति उक्तन्नेति। अभिज्ञावचने इति लृड् न भवति इत्यर्थः। अभिज्ञावचने लृट् नाम इत्यनेन लृट् न भवति इति। नाम यदि यद् इत्येतस्य शब्दस्य अथवा उपपदभूतस्य प्रयोगः उक्ते विषये कृतः भवति वाक्ये, तर्हि अयं लृट् न भवति इति भावः। उदाहरणं पश्यामः। तत्र अभिजानासीति व्याख्याता कथयति। मूले पश्यामः। अभिजानासि कृष्ण यद्वने अभुञ्जमहि। एवं खलु। अत्र वाक्ये यद् इति क्रियाविशेषणत्वेन अथवा अव्ययत्वेन वा प्रयुक्तं भवति। यद् इति अव्ययत्वमपि वर्तते, क्रियाविशेषणत्वेन अपि प्रयुक्तुं शक्यते। अस्माभिः वने खादितं यत् तत् स्मरति वा इति अत्र यद् इति शब्दस्य प्रयोगः वर्तते इति कृत्वा न यदि इत्यनेन सूत्रेण अभिज्ञावचने लृट् इत्यनेन प्राप्तस्य लृटः निषेधः उच्यते। यतः अभिज्ञावचनं प्रकृते अपि वर्तते। अभिजानासि अभिउपसर्गपूर्वकः ज्ञा इति धातुः अपि अभिज्ञावचनार्थक एव, नाम स्मृतिबोधकम् एव इति भावः। अतः प्रकृते लृट्लकारः न भवति, अपि तु अभुञ्जमहि इति तत्र लङ्लकारस्य एव प्रयोगः भवति। तदिदं क्रियापदं
तत्र भुजपालनाभ्यवहारयोः इति धातोः अभ्यवहारार्थके आत्मनेपदे सति अस्माभिः साधितं पूर्वं लङि उत्तमपुरुषस्य बहुवचने इदं भवति। सम्यक्। तत्र काशिकादिषु तु अभिजानासि देवदत्ता यत् काश्मीरेषु अवसाम, स्मरसि देवदत्ता यत् काश्मीरेषु अगच्छाम इत्यादीनि उदाहरणानि दृश्यन्ते। उदाहरणं तु अस्माभिः कथञ्चित् नामान्तरैरपि कल्पयितुं शक्यते, क्लेशो नास्ति। सम्यक्। ततः कः अस्ति अग्रिमः विशेषः इति पश्यामः। अस्मिन् सूत्रे तु एतावानेव विशेषः सम्पन्नः। अग्रे सूत्रमस्ति व्याख्याता इङ्गितं करोति विभाषा। मूले अस्ति विभाषा सा काङ्क्षे इत्यस्ति। तत्र विभाषा इति प्रथमान्तं पदं भवति। प्रथमाविभक्तेः एकवचनान्तं पदं भवति। सा काङ्क्षे इति सप्तम्यन्तं, सप्तमी विभक्तेः एकवचनान्तं पदं भवति। व्याख्याता कथयति उक्तविषये इति। उक्तः विषयः कः? अभिज्ञावचने लृट् इति यः उक्तः विषयः अस्ति। व्याख्याता अग्रे च कथयति अभिज्ञाबोधिनि उपपदे इत्यर्थः। एवं खलु? ततः मूले उक्तं सूत्रार्थं पश्यामः। उक्तविषये लृड् वा स्यात्, लृट् विकल्पेन भवति। लक्ष्यलक्षणभावेन साकाङ्क्षश्चेद्धात्वर्थः। किं लक्ष्यं किञ्च लक्षणम् इति अनुपदमेव उदाहरणमुखेन अस्माकं स्पष्टता भविष्यति। लक्ष्यलक्षणभावेन साकाङ्क्षश्चेद्धात्वर्थः। साकाङ्क्षे इति पदग्रहणद्वारा एव लक्ष्यलक्षणभावेन इति अयम् अर्थः अस्माकं पुरतः लब्धः। सम्यक्। व्याख्याता कथयति नाम लक्ष्यलक्षणभावेन, लक्ष्यलक्षणभावम् इतोपि सरलीकृत्य कथयति। यद्यपि पूर्वं पठितमस्ति अस्माभिः अनुर्लक्षणे इत्यादिषु। कथयति ज्ञाप्यज्ञापकभावेन इत्यर्थः। नाम लक्ष्यलक्षणभावेन प्रकृते ज्ञाप्यज्ञापकभावः गृह्यते। कुतः एतादृश एव अर्थः गृह्यते इति चेत् कथयति अत्र व्याख्यानमेव शरणं। भोः अत्र तु व्याख्यानमेव शरणं भवति इति। एवं खलु? नाम प्रयोगं दृष्ट्वा इत्थं व्याख्यानं क्रियते यद् प्रकृते लक्ष्यलक्षणभावस्य ज्ञाप्यज्ञापकार्थो भवति इति। ततः उदाहरणं कथयति। स्मरसीति मूले पश्यन्तु। अपि च कः ज्ञाप्यः किञ्च ज्ञापकमिति अचिरेण स्पष्टं भविष्यति। उदाहरणमादौ पश्यामः। व्याख्याक्रमेणैव गच्छामः। स्मरसि कृष्ण वने वत्स्यामः, तत्र गाश्चारयिष्यामः। कथयति व्याख्याता स्मरसि पूर्वं वने अवसाम। अभिज्ञावचनमस्ति अत्रापि। सम्यक्। पूर्वं वने अवसाम,
तत्र वने गाः अचारयाम इति यत् तद् हे कृष्ण स्मरसीत्यर्थः। अयं प्रश्नोऽपि भवितुमर्हति। अपि च सामान्यतया कथनमपि भवितुमर्हति, नाम कृष्णः तत् स्मरन् अस्ति, अतः तस्य स्मरणकथनम् इदमत्र क्रियमाणम् अस्ति, अभिज्ञावचनम् अत्र वर्तते इति भावः। एवं खलु? यतः अभिज्ञा नाम स्मृतिः। सम्यक्। सर्वात्मना प्रश्नेन एव भाव्यम् इति तु नास्ति। स्मरसि खलु कृष्ण प्रश्नेन इति न। स्मरसि कृष्ण वने वत्स्यामस्तत्र गाश्चारयिष्यामः इति। सम्यक्। ततः अग्रे कथयति। अत्र यद् इत्यस्य गम्यत्वेपि तस्य प्रयोगाभावान्न यद्योगः। मूले प्रदत्तस्य उदाहरणस्य स्मरसि कृष्ण वत्स्यामस्तत्र गाश्चारयिष्यामः, एवं खलु? अस्य उदाहरणस्य व्याख्यानम् अथवा सरलतया कथनवेलायां यत्तदोः प्रयोगं कृतवान् व्याख्याता। तत्र वने अचारयाम इति यत् तद् हे कृष्ण स्मरसीत्यर्थः। तर्हि तत्र यद् प्रयुक्तः अथवा यदर्थो वर्तते, यदर्थः गम्यमानः वर्तते, प्रयोगः नास्ति, मूले प्रयोगः नास्ति, परन्तु यदर्थः गम्यमानः अस्ति, तर्हि न यदि इत्यनेन सर्वात्मना निषेधः एव स्यात् इति चेत् न। यदर्थः भवतु नाम साक्षात् यत् प्रयुक्तः यदि भवति तदा एव न यदि इत्यस्य उपस्थितिः। यदर्थः गम्यमानः अस्ति परन्तु यद् इति स्वरूपेण तत्र नास्ति, तर्हि तु न यदि इति निषेधो न प्रवर्तते इति भावः। सम्यक्। इदानीं प्रकृते किं लक्षणं किञ्च लक्ष्यं, किं ज्ञापकं किञ्च ज्ञाप्यं, तद् मूले स्वयमेव कथयन्नस्ति। किं कथयति? वासो लक्षणम् इति चारणं लक्ष्यं। प्रकृते वासः लक्षणम् अस्ति, वने वासः लक्षणम् अस्ति, चारणं लक्ष्यं वर्तते। सम्यक्। अतः प्रकृते एतादृशलक्ष्यलक्षणभावेन धात्वर्थः साकाङ्क्षः वर्तते। नाम आकाङ्क्षा नाम प्रकृते वने वत्स्यामस्तत्र गाश्चारयिष्यामः। वने वासं कृतवन्तः, वयं कृत्वा किं कृतवन्तः? गाः चारणं कृतवन्तः, केवलं शयनं न कृतं खलु। अस्तु, यदि शयनस्य विवक्षा यदि अभविष्यत् तदा तु अस्तु, शयनम् अकरिष्यामः इति वा किमपि वदति स्म, शयनं करिष्यामः इति वा वदति स्म। परन्तु नाम वने वासद्वारा वासः यल्लक्षणं वर्तते तेन गवान् चारणं लक्ष्यभूतं तत्र उपस्थितं भवति। तादृशसाकाङ्क्षत्वं धात्वर्थः अत्र भजते इति भावः। तादृशसाकाङ्क्षत्वे सत्येव विभाषा अभिज्ञावचने लृट् भवति इति भावः। तदेव व्याख्यातः कथयति। वासो लक्षणमिति चारणस्य इति शेषः उभयत्रापि लृड् विकल्पः। वासार्थेपि लृट्, चारयिष्यामः इत्यत्रापि लृट्। कथयति अभिज्ञावचनयोगस्य अविशिष्टत्वात् इति भावः। उभयत्रापि लृट् भविष्यत्येव।
अभिज्ञावचनं विशेषेण वासाय एव अस्ति इति न, गोः चारणाय अपि भवितुमर्हति, नाम उभयत्र भवितुमर्हति, अतः उभयत्रापि अत्र लृड् भवति इति भावः। एवं खलु। अग्रे कथयति, न च यद्योगे एव विभाषासाकाङ्क्षे इति विकल्पोऽस्ति इति भ्रमितव्यं। न यदि इत्यतः यदि इति स्वीक्रियेत, अतः यद् इत्येतस्य प्रयोगः वाक्ये भवतु एव, तदा एव विभाषासाकाङ्क्षे इति विकल्पः इति न भ्रमितव्यं। कुतः कथयति, यदि च अयदि च अयं विकल्पः इति भाष्यात् तदाह, नाम यद् प्रयुक्तः अस्ति अथवा न प्रयुक्तः अस्ति उभयतापि अयं विकल्पः प्रवर्तते इति। तदाह व्याख्याता कथयति यच्छब्दयोगेऽपि इति मूले द्रष्टव्यं। यच्छब्दयोगेऽपि न यदि इति बाधित्वा परत्वाद्विकल्पः। एवं खलु। अतः वस्तुतः पक्षे यद्रूपं भवति तदपि वक्तव्यं खलु। नाम स्मरसि कृष्ण वने अवसाम तत्र गाः अचारयाम, तद् उक्तमेव मूले, नाम रूपाणि नोक्तानि, परन्तु एतत्तु उक्तं मूले, किं पक्षे लङ्, तद् व्याख्यात्रा नोक्तं, परन्तु तदपि द्रष्टव्यं सम्यक्। यद् विभाषा इत्युक्तमस्ति, अतः एवं खलु। तदेव व्याख्याता अपि कथयन् अस्ति। नैव, व्याख्याता इदं नोक्तं, व्याख्याता इदानीम् अग्रिमे विचारे प्रविशन्नस्ति इति। एतावान् विशेषः अभिज्ञावचने लृट् इत्यस्य विकल्पविधायकस्य विभाषासाकाङ्क्षे इत्यस्य सूत्रस्य भवति। अष्टाध्याय्याः क्रमे इतः परं परोक्षे लिट् इति सूत्रं पठितम्। तदत्र प्राग्व्याख्यातमपि विशेषविवक्षया स्मार्यमाणं वर्तते। तदेव व्याख्याता कथयति, परोक्षे लिट् इति प्राग्व्याख्यातमपि विशेषविवक्षया स्मार्यते। पूर्वं व्याख्यातमस्ति, तथा विशेषविवक्षया, नाम विशेषः अत्र कश्चन वक्तव्यः वर्तते, अतः स्मार्यमाणं वर्तते तदिदं सूत्रं प्रकृते। सम्यक्। तर्हि किं स्मारयितुमिष्यते इति चेत् तत्कथयति। अहमर्थस्य नैव कथयति, सत्यं अहमर्थस्य प्रत्यक्षत्वात् परोक्षत्वाभावात् कथमस्य लिट उत्तमपुरुष इत्यत आह। एवं खलु। नाम अहमर्थः यः भवति सः तत्र कथं वा लिट्लकारत्वं भजेत। अहं तु सर्वदापि प्रत्यक्षम् एव भवति खलु, परोक्षत्वमेव नास्ति। अहमर्थात् अहं, मम मत् एव परोक्षत्वं न खलु कदापि भवति। अतः उत्तमपुरुषः कथं, तादृशः विशेषः अत्र वक्तुम् इष्यते ग्रन्थकारेण। कथयति उत्तमपुरुषे चित्तेति, मूले पश्यन्तु, उत्तमपुरुषे चित्तविक्षेपादिना पारोक्ष्यम्। एवं खलु। चित्तविक्षेपे जाते सति परोक्षता उत्तमपुरुषे भवति इति भावः।
एवं खलु तत्र उदाह्रियते सुप्त इति मूले पश्यन्तु उदाहरणं सुप्तोऽहं किल विललाप कथयति सुप्तत्वादहं विललाप इत्यर्थः अत्र स्वापात् चित्तविक्षेपः स्वप्नावस्थायां सुप्तः आसं स्वप्ने विलापं कृतवान् सः विलापः किं मम प्रत्यक्षः वर्तते वा प्रत्यक्षत्वं भजते वा नास्ति मया जागृतावस्थायां मम चक्षुर्भ्यां न दृष्टं खलु यदा अहं विलापं कुर्वन्नस्मि अहं विलापं कृतवान् परन्तु सः विलापः तु मम परोक्षे अस्ति स्वप्नावस्थायाम् अहं तु तदा स्वप्ने आसम् प्रत्यक्षं मया सः विलापः न दृष्टः एवं खलु अतः स्वापात् चित्तविक्षेपः अत्र जायते एतादृशचित्तविक्षेपे सति मम विलापस्य परोक्षत्वमेव खलु वर्तते अतः एतादृशचित्तविक्षेपादिना पारोक्षे सति उत्तमपुरुषः अपि लिटि प्रयोक्तुं शक्यः न तु सर्वत्र विललाप वि उपसर्गपूर्वकस्य लप इति धातोः लिटि प्रथम क्षन्तव्य उत्तमपुरुषस्य एकवचने रूपं भवति सम्यक् उदाहरणान्तरं प्रस्तौति व्याख्याता तत्र कथयति बहुजगदेति मूले पश्यन्तु बहुजगदपुरस्तात् तस्य मत्ता किलाहम् एवं खलु नाम तस्य पुरतः चित्तविक्षेपद्वारा मत्ता इव सति अहं बहुजगदः बहु उक्तवती जगद इति उत्तमपुरुषस्य एकवचने गदव्यक्तायां वाचि इत्येतस्य क्रियापदं भवति तदेव व्याख्याता कथयति मत्तत्वात् अहं पुरस्तात् मत्तत्वात् तस्य पुरस्तादहं बहु जगद बहु किमपि गदितवती उक्तवती इति भावः तर्हि अत्रापि चित्तविक्षेपः आसीत् स्वप्नावस्था इव चित्तविक्षेपोऽपि भवति नाम स्वप्नावस्थायामपि सोऽपि एकः चित्तविक्षेपः एव परन्तु निद्रा एव चित्तविक्षेपाय अपेक्षिता इति नास्ति खलु कदाचित् चित्तविक्षेपे सति चित्ते विक्षिप्ते सति अस्माभिः पश्चात् न स्मर्यते मया किम् उक्तम् इत्येव औन्मत्यमेव भवति खलु केषां जनानां किं वदन्ति पश्चात् विस्मर्यते तेषां मया किम् उक्तम् इति अतः तदा लिट् प्रयोक्तुं शक्यः यतः चित्तविक्षेपप्रसङ्गः परोक्षत्वम् अस्ति अतः परोक्षे खलु लिट् विधीयते अतः तदेव व्याख्याता कथयति अत्र उन्मादात् चित्तविक्षेपः उन्मादः जातः किं कर्तव्यं किं वक्तव्यम् इति विवेकः एव नष्टः अतः तत्समये यदुक्तं तत्पश्चात् विस्मृतं तद् उक्तस्य प्रत्यक्षत्वं नास्ति तत् सर्वात्मना परोक्षत्वमेव भजते उन्मादकारणात् चित्तविक्षेपकारणात् इति भावः एवं खलु आदिना व्यासङ्गसङ्ग्रहः तत्र चित्तविक्षेपादिना पारोक्ष्यम् इत्यत्र आदिना इत्युक्तं खलु अतः व्यासङ्गस्यापि अत्र सङ्ग्रहो भवति व्यासङ्गशब्दस्यापि बहवः अर्थाः वर्तन्ते तद् ध्यानं पार्थक्यं भक्तिः संयोगः तर्हि व्यासङ्गशब्दस्य ध्यानार्थः अपि स्वीकृतश्चेत् ध्यानावस्थायाम् ईश्वरसाक्षात्कारसमये तावान् आनन्दितः तावान् आह्लादितः जातः मया तत्र किमपि उक्तं परन्तु तद् मया न ज्ञातम् अधुना मया तद् उक्तं वा न वा इति मम स्मरणे नास्ति अन्येन केनचन उक्तं भोः भवान् तु एवं रीत्या व्यासङ्गावस्थायां सम्यक्तया वदन्नासीत् किमपि किं वदन्नासं भोः मया तु किमपि न उक्तं तर्हि अन्यस्य श्रवणस्य कारणेन ओहो
अहं व्यासङ्गे किमपि जगद तत्र प्रत्यक्षत्वं नास्ति, परोक्षत्वमस्ति, अतः लिटः प्रयोगः शक्यः कर्तुम् इति भावः। समीचीनं। ततः परोक्षे लिट् इति पूर्वं यद्यपि पठितं सूत्रं, परन्तु तत्र उत्तमपुरुषसम्बद्धः कश्चन विशेषः वक्तव्यः आसीत् इति कृत्वा सूत्रमिदं पुनः स्मारितं ग्रन्थकारेण। अधुना तत्र अग्रे वार्तिकम् एकं पठ्यमानं वर्तते, तद् वार्तिकं पठामः। अत्यन्तापह्नवे इति व्याख्यातः कथयति। मूले पश्यामश्चेत् अत्यन्तापह्नवे लिड् वक्तव्यः। अत्यन्तं चैतत् अपह्नवञ्च अत्यन्तापह्नवं तस्मिन् अत्यन्तापह्नवे सप्तमी विभक्तेः एकवचनं भवति। लिट् इति प्रथमान्तं, वक्तव्यः इत्यपि प्रथमान्तम्। अत्यन्तापह्नवं नाम अपरोक्षावस्था। व्याख्याता कथयति अपरोक्षार्थमिदम्। वस्तुतः अपह्नो इति शब्दस्य किञ्चित् भिन्नः अर्थः भवति, साक्षात् अपरोक्षत्वमिति न। अपलापविशेषः अपह्नवः इति भवति। तद् उदाहरणमुखेन अस्माकं स्पष्टीभविष्यति। तादृश अपलापविशेषार्थे गम्यमाने तत्र परोक्षत्वं नापेक्षितम्, अपरोक्षत्वमेव भवेत्। अपलापः अपि अपरोक्षे भवितुमर्हति, परन्तु अत्र परोक्षार्थं क्षन्तव्यम्, अपलापः परोक्षे भवितुमर्हति, परन्तु अपरोक्षे अत्यन्तापह्नवे गम्यमाने लिट् वक्तव्यः इति वार्तिकस्य अभिप्रायः। उदाहरणं पश्यामः, स्फुटीभविष्यति विषयः। कलिङ्गेषु अवात्सीः। कस्यचित् कृते उच्यमानं वर्तते, भोः त्वं कलिङ्गेषु अवात्सीः। लुङः प्रयोगः वर्तते, अवात्सीः। त्वं कलिङ्गदेशे वासं कृतवान् कथयति। अतस्त्वन्न सहवासयोग्यः इति प्रश्नः। एवं खलु? कलिङ्गेषु अवात्सीः, त्वया कलिङ्गदेशे वासः कृतः वर्तते, अतः त्वं सहवासयोग्यः नास्ति, मया सह वासं कर्तुं न शक्नोषि। नाम अयं प्रश्नः विशेषः वर्तते, यद्यपि मूले प्रश्नवाचकचिह्नं न दृश्यते। कलिङ्गेषु अवात्सीः, किं त्वं कलिङ्गेषु वासं कृतवान्? तस्य उत्तरं ददाति सः, नाहं कलिङ्गान् जगाम। अहं कलिङ्गान् न गतवान् भोः। व्याख्याता कथयति, अङ्गवङ्गकलिङ्गेषु सौराष्ट्रमगधेषु च तीर्थयात्रां विना यातः पुनः संस्कारमर्हति। नाम अङ्गदेशं, वङ्गदेशं, कलिङ्गदेशं, सौराष्ट्रदेशं, मगधदेशं च यः तीर्थयात्राम् अकृत्वैव गतवान् सः पुनः संस्कारम् अर्हति। नाम तस्य पुनः शौचात् संस्कारः कर्तव्यः इति भावः। अत्र अभिप्रायः एषः अस्ति, नाम अङ्गादिदेशान् प्रति गन्तुं तीर्थविशेषः कर्तव्यः।
एवं खलु। तीर्थः नाम तेषु देशेषु किमपि तादृशं प्रातिकूल्यं स्यात् यस्य प्रातिकूल्यस्य प्रभावः अस्मत्सु न प्रवर्तेत। तदर्थं त्वया विशिष्टाः उपायाः कर्तव्याः। विशिष्टानाम् उपायानाम् आचरणम् अनुष्ठानं वा तीर्थभूतमेव भवति। कस्मिंश्चित् उत्तमस्थलं किञ्चित् उत्तमस्थलं प्रति गत्वा तत्र विशिष्टायाः सामग्रेः सम्प्राप्तिः एव खलु। ज्ञानप्राप्तिस्थानं वा तदपि तीर्थमेव भवति। तत्र अङ्गराज्यानि गत्वा कथं त्वया वासः कर्तव्यः, कथं तत्र स्थातव्यम् इत्यादिकं कस्मिंश्चित् तीर्थस्थलं प्रति गत्वा ज्ञातव्यं, ततः एव तत्र गन्तव्यम्। अन्यथा नितरां भ्रष्टो भविष्यति, पुनः तव अपेक्षिताः संस्काराः कर्तव्याः भविष्यन्ति इति भावः। इति वचनादिति भावः नाम क्वचित् इदं वचनं श्रूयते इति बालमनोरमाकारः कथयन् अस्ति। नाहं कलिङ्गां जगाम इत्युत्तरम्। अहं कलिङ्गान् न गतवान् इति उत्तरं दीयते तस्य कृते। अतः मम संस्कारस्य अपेक्षा नास्ति भोः। व्याख्याता कथयति कलिङ्गशब्दस्य जनपदविशेषवाचित्वात् बहुवचनं तल्लोकादेव भवति इति तदशिष्यं संज्ञाप्रमाणत्वात् इत्यादिषु अस्माभिः विस्तरेण पूर्वं तद्धितेषु विचारितमेव। एवं खलु कथयति नाम अत्र अपह्नवत्वं कथं गम्यमानं वर्तते। कथयति अत्र तद्देशगमनोत्तरकालिकवासविषयकप्रश्ने कलिङ्गादेशं प्रति गतवान्, तदनन्तरं मया सह वासः तव शक्यते वा न वा इत्यादिनिमित्तं तत्र प्रश्नः कृतः अस्ति। तादृशप्रश्ने कारणीभूतगमनस्य एव अपलापात् अत्यन्तापह्नवो ज्ञेयः। कारणीभूतगमनस्य एव अपलापात् एवं खलु। नाम एकप्रकारेण अपलापविशेषः अत्र वर्तते। भोः त्वं तु कलिङ्गदेशान् प्रति गत्वा आगतवान् अस्ति, त्वया सह मम वासः न शक्यते, अपलापविशेषः। सः न गतवान् अपि अस्ति, सः तु स्पष्टतया वदति नाहं कलिङ्गान् जगाम। अतः प्रकृते एतादृश अत्यन्तापह्नवे जगाम इति लिट् वर्तते इति भावः। एवं खलु। अपलापः नाम कस्यचित् कृते वयम् ईषत् व्यङ्ग्यात्मकं वचनम् इव कथयामः खलु। तादृश अपलापविशेषः अत्र उक्तः वर्तते। हिन्दीभाषायां तत्र उलाहन इत्यादयः शब्दाः अपि प्रयुज्यन्ते। अस्तु, अग्रे व्याख्याता किं कथयति इति पश्यामः। कलिङ्गेषु अवात्सीः इत्यत्र अकर्मकधातुभिर्योगे देशः कालः भावो गन्तव्योऽध्वा च कर्मसंज्ञकः भवति इति वाच्यमिति कर्मसंज्ञायाः पाक्षिकत्वात् न द्वितीया इति कारकाधिकारे निरूपितं। कारकाधिकारे इदं विस्तरेण प्रपञ्चितं। नाम तत्र कुरुषु स्वपिति कुरून् स्वपिति इति अस्माभिः पठितमासीत्, भवन्तः स्मरेयुः। एवं खलु। तद्वद् प्रकृतेपि कलिङ्गेषु अवात्सीः वसधातुः अकर्मकः खलु इति अधिकरणभूतस्य कलिङ्गस्य अथवा अधिकरणभूतानां कलिङ्गानाम् अधिकरणत्वेन एव विवक्षया सप्तमी। कलिङ्गेषु अवात्सीः अकर्मकधातुभिर्योगदेशः कालः भावः इत्यादि वार्तिकेन तस्य कर्मत्वे सति तत्र द्वितीया अपि भवितुम् अर्हति। कलिङ्गान् अवात्सीः कुरून् स्वपिति इत्यादिवत् तदपि भवितुम् अर्हति इति भावः। इति एतावान् विशेषः एतत् वार्तिकगतः भवति।
अद्यतनपाठम् अत्रैव उपसंहरामः। अग्रिमं सूत्रमादाय अग्रिमे पाठे उपस्थिताः भविष्यामः। मङ्गलं कुर्मः। श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहृदिमं तोष्टूयमानोऽप्यगुणो विभ्रुविजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तिङन्ते लकारार्थप्रकरणस्यास्य अस्माकं क्रमे प्रथम एष पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।